अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। नवमासानाम् अनन्तरं पृथ्वीं प्रत्यागतौ अन्तरिक्षे अवरुद्धौ अन्तरिक्षयात्रिणौ सुनीता विलियम्स् अथ बुच विल्मोर् इत्येतौ। स्पेसएक्स ड्रैगन कैप्सूल इत्येतेन फ्लोरिडा तटं सफलतया प्राप्तम् अन्तरिक्षयात्रिभिः। रायसीना डायलॉग इति संवादक्रमस्य अद्य अन्तिमदिनं विदेशमन्त्री डॉक्टर एस जयशंकरः, विदेशसचिवः विक्रममिस्रिः अथ च G20 इत्यस्य शेर्पाः अमिताभकान्तः कुर्युः सत्रसम्बोधनम्। संसदः अर्थसङ्कल्पसत्रे विभिन्नमन्त्रालयानां कार्याचरणे अथ सङ्कल्पसत्रे चर्चा प्रवर्तमाना। लोकसभायां जलशक्तिमन्त्रालयस्य अर्थसङ्कल्पनायां भवेत् चर्चा। राज्यसभायां च स्वास्थ्यपरिवारकल्याणमन्त्रालयस्य अथ गृहमन्त्रालयस्य कार्याचरणचर्चा सूचीबद्धा। रशिया यूक्रेन देशयोः मिथः 30 दिनात्मकः संघर्षविरामः। ट्रम्प पुतिन इत्येतयोः अभवत् सहमतिः। अधुना नियमाः भवेयुः निर्धारिताः। भारतीय मुष्टिक्रीडा संघस्य महत्कार्याचरणं। महासचिवः कोषाध्यक्षः च पदात् अपसारितौ। वित्तसम्बद्धाः दुष्प्रयोगपरः अस्ति आरोपः। भारतीय मूलस्य अथ नासा इति संस्थायाः अन्तरिक्षयात्रिणी सुनीता विलियम्स् इत्येषा अथ च बुच विल्मोर् इत्येषः च प्रातः प्रायः 3:30 सुरक्षितरूपेण पृथ्वीं प्राप्तवन्तौ। अनयोः अन्तरिक्षयात्रिणोः प्रायः 9 मासानाम् अनन्तरम् अन्तरिक्षतः प्रत्यागमनम् अभवत्। सुनीता विलियम्स् इत्येषा अथ तदीयसहयोगिनः अन्तरिक्षयात्रिणः स्पेसएक्स ड्रैगन कैप्सूल इत्येतेन पृथ्वीं प्रति आनीताः। अद्य प्रातः स्पेसएक्स ड्रैगन कैप्सूल इत्येतत् विशेषयानं फ्लोरिडा तटं सफलतया अवतीर्णम्, यस्य अनन्तरं यानात् एते अन्तरिक्षयात्रिणः निष्कासिताः। सुनीता विलियम्स् इत्यनया सह त्रयाणाम् अन्येषां वैज्ञानिकानाम् अपि आगमनम् अभवत्। अवधेयं यत् सा 24,2000 जून मासस्य 5 दिनाङ्कतः नासा संस्थानस्य अभियानार्थम् अन्तरिक्षं गता आसीत्, परं तत्र अन्तरिक्षयाने प्रविधिगतसमस्याकारणेन सुनीता विलियम्स् इत्येषा 9 मासान् यावत् तत्रैव अवरुद्धा जाता आसीत्। सुनीता अथ बुच विल्मोर् इत्येताभ्याम् अभियानक्रमे अन्तरिक्षे 86,200 दिनानि यापितानि। अन्तरिक्षे अवरुद्धयोः सुनीता अथ बुच इत्यनयोः प्रत्यागमनपरम् अभियानं क्रू 10 इति नामधेयम् अस्ति। एतस्मिन् हि अभियाने 4 अन्तरिक्षयात्रिणः सम्मिलिताः आसन्। तेषु 4 द्वयोः प्रत्यागमनं सुनीता विलियम्स् अथ बुच विल्मोर् इत्येताभ्यां सह अभवत्। सुनीता विलियम्स् इत्येतस्याः सुरक्षितरीत्या प्रत्यागमनेन गुजरात राज्यस्य मेहसाणा जनपदस्थे तदीये पैतृकग्रामे प्रसन्नतायाः वातावरणमस्ति। इतः पूर्वं सुनीतायाः सुरक्षितं प्रत्यागमनमालक्ष्य ग्रामवासिभिः पूजानुष्ठानादिकमपि तत्र कृतमासीत्। संसदि अर्थसङ्कल्पसत्रस्य द्वितीये चरणे विभिन्नमन्त्रालयेभ्यः प्रकाश्यमानम् अर्थसङ्कल्पनापत्रं निध्याय चर्चा विधीयमाना अस्ति। लोकसभायाम् अद्य जलशक्तिमन्त्रालयस्य अनुदानयाचनाम् आलक्ष्य मतदानं सूचीबद्धम् अस्ति। सहैव राज्यसभायां चर्चायाः अनन्तरं प्रत्याख्यानि विभिन्नविनियोगविधेयकानि अपि लोकसभायाम् उपस्थास्यन्ते। राज्यसभायाम् अद्य स्वास्थ्यपरिवारकल्याणमन्त्रालयस्य कार्येषु चर्चा भवेत्। अनेन सहैव उच्चसदने गृहमन्त्रालयस्य कार्यजाते अपि चर्चा भवेत्। प्रधानमन्त्री नरेन्द्र मोदी ऐषमः महाकुम्भायोजनं भारतीयेतिहासस्य कीर्तिमानत्वेन ख्यापितवान्। असौ लोकसभायाम् उक्तवान् यत् विश्वेन एतस्मिन् महापर्वणि देशस्य विराट् स्वरूपं दृष्टम्, अथ च एतत् हि सर्वेषां प्रयासानां साक्षात् स्वरूपम् एव आसीत्। तत्रैव भाषणक्रमे प्रयागराज महाकुम्भसन्दर्भे प्रधानमन्त्री एतदपि उक्तवान् यत् महाकुम्भतः एकतायाः अमृतेन सह अन्यानि अमृततत्त्वानि अपि आप्तानि सन्ति।
प्रधानमंत्री नरेंद्र मोदी अनतिचिरं विहितायाः मॉरिशस् देशस्य यात्रायाः उल्लेखमपि तत्र कृतवान्। असौ संसूचितवान् यत् विगतसप्ताहे सः त्रिवेण्याः तीर्थोदकं स्वीकृत्य मॉरिशस् देशं गतः आसीत्। यदा च तीर्थोदकं गङ्गातडागे असौ तत्र प्रवाहितवान् तदा तत्र जनोत्साहः आस्था वातावरणं च अतिमात्रं दृष्टिं गतमासीत्। बीते हफ्ते मैं मॉरिशस में था। मैं त्रिवेणी से, प्रयागराज से महाकुंभ के समय का पावन जल लेकर गया था। जब उस पवित्र जल को मॉरिशस के गंगा तालाब में अर्पित किया गया तो वहां जो श्रद्धा का, आस्था का, उत्सव का माहौल था वो देखते ही बनता था। ये दिखाता है कि आज हमारी परंपरा, हमारी संस्कृति, हमारे संस्कारों को आत्मसात करने की, उन्हें सेलिब्रेट करने की भावना कितनी प्रबल हो रही है। रेलमंत्री अश्विनी वैष्णवः रेलमन्त्रालयस्य अनुदानयाचिकां प्रत्युत्तरन् उक्तवान् यत् भारतीयरेलविभागः स्वीयं सम्पूर्णमपि व्ययं स्वीयराजस्य द्वारा पूरयति। असौ उक्तवान् यत् एकस्मै यात्रिणे प्रति किलोमीटर् मितं प्रायः 1.5 रूप्यकस्य व्ययः भवति, किन्तु यात्रिणः इतः अपि न्यूनव्ययं कुर्वन्ति। कोविड के बाद से करीब अब हर साल अपनी जितनी भी फाइनेंशियल रिक्वायरमेंट है, जितने खर्चे हैं वो रेलवे अपने ही रेवेन्यू से मीट कर पा रहा है। रेलवे का खर्चा पैसेंजर्स को ट्रैवल कराने में, 1 किलोमीटर ट्रैवल कराने में 1 रुपये 38 पैसे का खर्चा होता है। इसके अगेंस्ट रेलवे टिकट जो लेती है वो मात्र 73 पैसे का होता है और इस टोटल डिस्काउंट का जो प्रमाण, जो वैल्यू है, क्वांटिटी है, वो है 60,000 करोड़ रुपए। रेलवे ने 2020 के बाद में पैसेंजर फेयर्स नहीं बढ़ाए हैं। व्याकरण दर्शनस्य प्रमुखः ग्रन्थः अस्ति वाक्यपदीयम् इत्याख्यः। अस्य एव ग्रन्थस्य पदकाण्डम् आधृत्य 10 दिवसीयायाः कार्यशालायाः आयोजनं दिल्ली विश्वविद्यालयस्य संस्कृतविभागेन कृतम्। भारतीय दार्शनिकानुसंधान परिषदः संयुक्ततत्त्वावधाने समायोजितायां कार्यशालायां व्याकरणदर्शनस्य किं वा भाषादर्शनस्य विज्ञाः मार्गदर्शनम् अकुर्वन्। समारोपसत्रे तावत् गणमान्याः विद्वांसः अथ विभिन्नेभ्यः विश्वविद्यालयेभ्यः विविधविभागीयाः आचार्याः, शोधच्छात्राः च तत्र समवेताः आसन्। एतस्मिन् अवसरे उपस्थिताः अतिथयः वाक्यपदीयस्य माहात्म्यं ख्यापयन्तः आयोजनस्य पृष्ठभूमिकाम् अपि प्रबोधितवन्तः। महाभाष्यं हि न्यायबीजानाम् आश्रयः वर्तते, तदधिकृत्य अत्र हि सर्वे विषयाः व्याख्याताः सन्ति। अतः महाभाष्ये ये दार्शनिकाः विषयाः सन्ति तान् अधिकृत्य अत्र जातिविषये, द्रव्यविषये, गुण विषय, क्रिया विषय, कारक विषय, अथ च शब्द विषय, ब्रह्मकाण्डम् अस्ति तत्र शब्द विषय, पदकाण्डम् अस्ति तत्र 14 समुद्देशाः सन्ति, अथ च वाक्य विषये विश्लेषणं वर्तते। तत्र वाक्यं पदं च अधिकृत्य कृतो ग्रन्थः वाक्यपदीयम् इति उच्यते। तदस्मिन् विषये अत्र 10 दिवसीया कार्यशाला सम्पन्ना। वाक्यपदीय ग्रन्थः अत्यन्तं महत्त्वपूर्णः ग्रन्थः विद्यते। अत्र भाषादर्शनस्य विषये अत्यन्तं महत्त्वपूर्णा चर्चा विद्यते, परन्तु आधुनिकाः विश्वविद्यालयाः, तत्र ये छात्राः सन्ति तेपि एतादृशान् ग्रन्थान् न पठन्ति, तत्र या चर्चा विद्यते तां चर्चां न जानन्ति। अत एव भारतीय दार्शनिक अनुसंधान परिषद एतादृशान् विषयान् स्वीकृत्य कार्यशालाः आयोजयति। अत एव वाक्यपदीयस्य पदकाण्डं स्वीकृत्य इयं कार्यशाला आयोज्यते। अत्र
पदकाण्डे ये विषयाः सन्ति ते विषयाः पाठ्यन्ते, पुनश्च तेषां विषयाणां कया रीत्या आधुनिकभाषादर्शनेन सह सामञ्जस्यं विद्यते, कुत्र वैचित्र्यं विद्यते, कुत्र वैलक्षण्यं विद्यते, एतत् सर्वमपि ते अधिगन्तुं पारयिष्यन्ति। एतस्याः एव 10 दिवसीयायाः पदकाण्डाधृतायाः कार्यशालायाः संयोजिका अथ दिल्ली विश्वविद्यालये संस्कृतविभागीया वरिष्ठाचार्या प्रोफेसर मीरा द्विवेदीवर्या कार्यशालायाः उपयोगिताम् अथ वैशिष्ट्यं विज्ञापितवती। मैं केवल शोधार्थी या एमए के छात्र नहीं थे, बल्कि इसमें अलग अलग अनुशासन से, शास्त्रों से जुड़े हुए शिक्षकों ने भी प्रतिभागी के रूप में भाग लिया। तो उसका कारण ये है कि ये ग्रंथ कालजयी हैं और कालजयी ग्रंथों का संपादन या अध्ययन सतत होना चाहिए। इसी विचार से इस ग्रंथ को लेकर इस कार्यशाला का आयोजन किया गया था और बहुत सफल कार्यशाला ये रही कि इसमें हमें बहुत से विशेषज्ञों को सुनने का अवसर मिला, जो उस विषय के गंभीर अध्येता हैं, जिन्होंने अपना जीवन वाक्यपदीय के अध्ययन में लगा दिया। कार्यशालायां 10 दिनानि यावत् उपस्थिताः प्रतिभागिनः अपि स्वीयम् अनुभवं कार्यशाला वैशिष्ट्यं च अत्र विज्ञापितवन्तः। अत्र ये अध्यापकाः आसन्, ये विषयप्रवर्तकाः आसन्, तत्र द्वैविध्यम् आसीत्। अत्र ये आधुनिकविज्ञानदृष्ट्या येषां वाक्यपदीयग्रन्थस्य अध्ययनम् अस्ति, तैः अपि अत्र पाठितम्, अपि च येषाम् अध्ययनं पारम्परिक अध्ययनं वर्तते, तैः आचार्यैः अपि अत्र अध्यापनं कृतम् इति धिया अस्मादृशानां समेषां कृते इयम् उपकारिणी आसीत्। कदाचित् अस्मदीय आवासीय प्राङ्गणे प्रातःकाले गौरय्या इति लघुचटकविशेषः स्वीय उपस्थित्या वातावरणम् आनन्दमयं कुरुते स्म। अस्याः लघ्वाकारो सर्वेभ्यः विशेषतया बालेभ्यः रोचते स्म, किन्तु सद्यस्तने काले अयमेव चटकविशेषः विलुप्तप्रायः सञ्जातः। पारिस्थितिकी तन्त्रार्थं महत्त्वपूर्णस्य अस्य लघुपक्षिविशेषस्य संरक्षणाय प्रत्येकं वर्षे मार्चमासस्य 20 दिनाङ्के विश्वगौरय्यादिवसः आचर्यते। अवधेयमस्ति यत् विवर्धितेन नगरीकरणेन अथ च दूरभाषतन्त्रकारणं समेत्य अनेकविधकारणैः अस्य जनसङ्ख्या अनवरतम् अपचीयमाना अस्ति। एकेन अनुमानेन ज्ञायते यत् अस्य संख्या साम्प्रतं प्रायः सार्धैकार्बुदमिता वर्तते। प्रधानमन्त्री नरेन्द्र मोदी अस्य अपचीयमानस्थितिं निध्याय मन की बात इति कार्यक्रमे जैवविविधतायै अस्य महत्त्वं प्रतिपादयन् अस्य संरक्षणाय जनान् प्रार्थयत्। मध्यप्रदेशस्य शिवपुर्यां खनियाधाना आरक्षिस्थानकं निकषा माताचीला सेतौ श्रद्धालूनां नौका दुर्घटनाग्रस्ता जाता। आरक्ष्यानुसारं 3 महिलाः समेत्य न्यूनातिन्यूनं 7 जनाः तत्र विलुप्ताः सूच्यन्ते। साम्प्रतं यावत् 8 जनाः सुरक्षापूर्वकं विमोचिताः। बृहन्मात्रायां सुरक्षोद्धारकार्याणि तत्र प्रवर्तन्ते। राष्ट्रीय आपत्प्रतीकारबलं सजवं सुरक्षाकार्ये कटिबद्धमस्ति। संयुक्त राज्य अमेरिका देशं रशिया देशं चान्तरा रशिया यूक्रेन संघर्षविरामाय 30 दिनात्मके संघर्षविरामे सहमतिः स्वीकृता। संयुक्त राज्य अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ रशिया देशीयः राष्ट्रपतिः व्लादिमीर पुतिन इत्यसौ च मंगलवासरे शान्तिसहमतिं निध्याय दूरभाषामाध्यमेन वार्तां कृतवन्तौ। व्हाइट हाउस अर्थात् संयुक्त राज्य अमेरिकीयः प्रशासनमिदं प्रामाणयत् यत् सहमतिः अन्तर्गतम् उभौ देशौ 30 दिवसेभ्यः परस्परमाक्रमणं नैव कुर्यास्ताम्। सममेव कृष्णसागरे संघर्षविरामाय पूर्णसंघर्षविरामाय स्थायी शान्त्यै चेति विषयेषु वार्ता भवेत्। अपरतः राष्ट्रपतिः ट्रम्प इत्यसौ उक्तवान् यत् राष्ट्रपतिना पुतिन इत्यनेन साकं वार्ता अतीव संवर्धनात्मिकी जाता। भारतीय मुष्टिक्रीडा महासंघस्य महासचिवः हेमन्तकुमार कलिता अथ खेलसंस्थायाः कोषाध्यक्षः दिग्विजयसिंहः तत्कालप्रभावात् निलम्बितौ जातौ। एतौ द्वौ एकस्मिन् वित्तीय अन्वेषणे वित्तीय अनियमिततायाः दोषित्वेन विज्ञातौ। एतदनु आगामि निर्वाचने अध्यक्षपदाय हेमन्तकुमार कलिता इत्यस्य नामाङ्कनमपि प्रत्याख्यातम्। अवधेयास्पदमस्ति यत् दिल्लीस्थिते उच्चन्यायालयस्य पूर्वन्यायाधीशस्य सुधीर कुमार जैन इत्येतद्वारा कृते अन्वेषणे कोषाध्यक्षः दिग्विजयसिंहः अपि
वित्तीय अनियमितता आरोपकारणेन पदात् अपसारितः आसीत् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।